हरि ओम श्रूयते? आम् श्रूयते महोदय, ध्वनि न्यूनं तथैव आगच्छति। श्रूयते? आम् आम् इदानीं वर्धिता। अस्तु, मन्नं मन्नं वर्धिष्यति, चिन्ता नास्ति। अस्तु, हाँ स्लाइड आने दो। एका बालिका अस्ति, एकः विद्यालयः अस्ति। एषा बालिका गच्छति, कुत्र गच्छति? विद्यालयं गच्छति। इतः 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 एकवारं स्लाइड भई करोतु। सर्वे पश्यतु। इतः वदन्तु सर्वे, अन्म्यूट् भवतु, एकवारं अन्म्यूट् भवतु, सर्वे अन्म्यूट् भवतु। इतः महोदय अनम्यूट करोतु। अन्म्यूट् कृतवान्। अस्तु, इदानीं पश्यन्तु। हरि ओम्। मम एकं चिन्तनमासीत्, भवन्तः मौनेन तिष्ठन्तु, अन्म्यूट् कृत्वा मौनेन तिष्ठन्तु। एकमपि शब्दं नागच्छति, एवमपि नागच्छति। कुर्वन्तु सर्वे, सर्वे अन्म्यूट् कुर्वन्तु, एकमपि शब्दं मा कुर्वन्तु। अनुशासनस्य कृपया पालनं कुर्वन्तु। अन्म्यूट् कुर्वन्तु, सर्वे अन्म्यूट् कुर्वन्तु। एकमपि पदं मा वदन्तु। अहं किमपि करोमि चेत् भवन्तः मौनेन तिष्ठन्तु, केवलं शृण्वन्तु। इतः इतः अहं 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 प्रमोदः, अहं अहं इतः इतः तत्र गच्छामि। अहं इतः तत्र गच्छामि। अहं इतः तत्र गच्छामि। अहं इतः आसन्नं गच्छामि। अहं इतः आसन्नम् आगच्छामि। अहं इतः तत्र गच्छामि। अहं इतः। इदानीं सर्वे एकस्वरेण वदन्तु। इतः वदन्तु। देवान् महोदय तिष्ठतु तिष्ठतु, एकवारं वदन्तु। इतः जलकूपी पर्यन्तं गच्छामि। जलकूपी पर्यन्तं गच्छामि। अहं इतः द्वारं गच्छामि। आगच्छामि। अहं इतः वदन्तु। इतः भगिनी स्लाइड आने दो। इतः इतः बालिका अस्ति। बालिका इतः, मुरली महोदय न लिखतु, मुरली महोदय न लिखतु, पश्यतु, शृणोतु। बालिका इतः विद्यालयः अस्ति, विद्यालयं गच्छति। बालिका इतः विद्यालयं गच्छति। बालिका बालिका इतः, बालिका इतः देवालयः अस्ति, देवालयः अस्ति। बालिका इतः देवालयं गच्छति। द्वितीया विभक्ति प्रयोग अस्ति।
पंचमी अपि प्रयोगः अस्ति मन्दं मन्दम् अवधानं ददातु इतः परम् अग्रे यानि पदानि आगच्छन्ति तानि पदानि व्यवहारे भवन्ति श्रीमुरलीकृष्ण महोदय लेखनकार्यं न करणीयम् पश्यतु यदि भवन्तः जीवने किं भवति प्राध्यापकः तत्र पाठयति महाविद्यालये वयं लेखनकार्यमेव कुर्मः स सम्पूर्ण पुस्तकम् अवतारयति अस्माकं टिप्पणी पुस्तिकायां वयं तथैव टिप्पणा एव कुर्मः परीक्षा लेखन समये अपि परीक्षा मध्ये एव लिखामः एक निमिष भगिनी किञ्चित् स्लैड् बहिः करोतु पश्यन्तु भारतीय शिक्षण पद्धति कीदृशी आसीत् एकः शिक्षकः आसीत् शताधिक छात्राः आसन् एक एव आचार्य न्यायशास्त्रं पाठयति स्म युद्धशास्त्रं पाठयति स्म कलाशास्त्रं पाठयति स्म राजनीतिशास्त्रं पाठयति स्म सर्वं पाठयति स्म द्रोणाचार्यस्य समीपे एकमपि पुस्तकम् आसीत् वा पाण्डवानां समीपे कौरवाणां समीपे टिप्पणी पुस्तिका आसीत् वा लेखनी आसीत् वा स्यायी आसीत् वा न गुरुजी एकवारं शिक्षकः पाठयति स्म छात्राणां यदत्र किं किडनी बुद्धि यत्किमपि भवन्तः चिन्तयतु तत्र फिट् भवति स्म एकवारं लॉक भवति चेत् आजीवनं भवति केवल जीवनं न बुद्धि एव अग्रिमजन्मनि गच्छति अन्यत् किमपि न गच्छति बुद्ध्या सह एव भवत्या विद्या विद्या इत्युक्ते तत् अलौकिक एव विद्या यदा एकवारमेव शिक्षकः पाठयति स्म अनन्तरं यथा अत्र रिपीट् भवति पुनरभ्यासं तदपि न करोति स्म परीक्षा अपि न भवति स्म परीक्षा कीदृशी भवति स्म अर्जुनम् उक्तवान् भवान् अत्र जले पश्यतु मीनः उपरि अस्ति तस्य नेत्रमध्ये भवान् सन्धानं करोतु प्रमाणपत्रं मिलति स्म वा आचार्य द्रोणाचार्येण अर्जुनाय एकं प्रमाणपत्रं दत्तं तस्य गृहे चित्र अस्ति वा नास्ति लेखनं मा कुर्वन्तु एकवारं शृण्वन्तु पश्यन्तु तेनैव अभ्यासः भवति भवन्तः एतत् मा चिन्तयतु किं भविष्यति भवन्तः आवर्षं पठन्तु आजीवनं पठन्तु वयं निःशुल्करूपेण भवद्भ्यः सर्वेभ्यः संस्कृतं पाठयामः चिन्ता मा कुर्वन्तु आजीवनं पाठयामः भवतां शक्तिः कीदृशी अस्ति तावत् भवन्तः चिन्तनं कुर्वन्तु भवताम् अध्ययनदृष्टि भवन्तः कियत्पर्यन्तम् अध्ययनं कर्तुम् इच्छन्ति तावत् भवन्तः कुर्वन्तु संस्कृत जगते अथाह सागरम् अस्ति लेखनं मा कुर्वन्तु भगिनी स्लैड् आनयतु पुनः इतः बालिका इतः विद्यालयः विद्यालयं गच्छति बालिका इतः देवालयं गच्छति बालिका इतः विमानस्थानकं गच्छति इदानीं पश्यतु अत्र विद्यालयः आसीत् अवधानं कुर्वन्तु तावदेव सर्वे अपि कृपया अवधानं कुर्वन्तु अत्र विद्यालयः अस्ति पुल्लिङ्ग शब्दः अस्ति देवालयः अपि पुल्लिङ्ग शब्दः अस्ति द्वितीया विभक्ति समये विद्यालयः विद्यालयं बालिका इतः विद्यालयं गच्छति अस्या बालिकायाः नाम अस्ति राधा इति चिन्तयन्तु राधा इतः विद्यालयं गच्छति गायत्री इतः देवालयं गच्छति अनिता भगिनी इतः विमानस्थानकं गच्छति अवगतं किल सरोवरः पश्यतु सरोवरः अपि अकारान्त पुल्लिङ्ग शब्दः बालिका इतः सरोवरं विश्वास महोदयः इतः सरोवरं गच्छति विश्वास अत्र बालिका अस्ति बालिका इतः सरोवरं गच्छति बालिका इतः ग्रन्थालयं गच्छति इतः विनोद कुमार महोदय इतः गृहं गच्छति गृहं नपुंसकलिंग शब्दः आम् इतः डॉक्टर विवेक कुडे महोदय इतः रेलयानस्थानकं गच्छति इतः फ्रॉम हियर इतः विद्यालयं गच्छति इतः देवालयं गच्छति इतः विमानस्थानकं गच्छति ओहो केदारः इतः केदारं गच्छति पश्यतु एकवारं सर्वे वदन्तु देवालयः देवालयं वदन्तु
देवालयः देवालयम् अस्तु अस्तु म्यूट् कृतवान् इदानीं सर्वेभ्यः शृण्वन्तु वदन्तु इतः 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 इत्युक्ते इतः ग्रन्थालयं गच्छति इतः सरोवरं गच्छति इतः ग्रन्थालयं गच्छति इतः सरोवरं गच्छति इतः विमानस्थानकं गच्छति इतः विद्यालयं गच्छति इतः ग्रन्थालयं गच्छति भगिनी एतत् स्लैड् समापयतु एकवारं केदारं गच्छति इतः गृहं गच्छति केदारम् एकं स्थानमस्ति तावदेव इदानीम् इतः इति प्रयोगं कृत्वा अस्माभिः वाक्यानि रचनीयानि यः वक्तुम् इच्छति प्रप्रथमं स्वस्य नाम तत्र स्थापयतु चैट बॉक्स ओपन अस्ति आयुष गायत्री भगिनी वदतु शीघ्रम् अद्य अहम् इतः क्षेत्रं गच्छामि। सम्यक् सुनील कुमार अहम् इतः रैल्वे स्थानकं गच्छामि अहम् इतः मन्दिरं गच्छामि। सम्यक् सुजित महोदय अहम् इतः क्रीडा क्षेत्रं गच्छामि। क्रीडाङ्गणं गच्छामि। सुशीलेन्द्र वदतु। अहम् इतः अमेरिकां गच्छामि। भारते एव स्वर्गमस्ति किमर्थं गच्छति अमेरिका। डॉक्टर रंगराजन महोदय वदतु शीघ्रम्। अहम् इतः स्वीडन् गच्छामि। वरुण महोदय वदतु। वरुण अहम् इतः वरुण महोदय अहम् इतः रुड्की नगरे गच्छामि। रुड्की नगरं गच्छामि। ऐश्वर्या भगिनी वदतु शीघ्रम्। अहम् इतः मंगलग्रहे गच्छामि। ओ गच्छतु मंगलग्रहं गच्छतु निश्चयेन तत्रैव भवतु। सुनीता भगिनी वदतु। अहम् इतः पाकशालां गच्छामि। ओ सम्यक् निर्मय प्रेषितु। अहम् इतः क्रीडाङ्गणं गच्छामि। ज्योत्स्ना भगिनी। अहम् इतः आपणं गच्छामि। किं क्रेतुम् इच्छति भवती? विजयश्री भगिनी वदतु। अहम् इतः विद्यालयं गच्छामि। इदानीं 5:30 जातम् अवकाशः भवति भगिनी। सुजित महोदय वदतु। अहम् इतः विपणिं गच्छामि। सम्यक्। प्रणवी भगिनी का अस्ति वदतु। हरि ओम् अहम् इतः चन्द्रमण्डलं गच्छामि। गच्छतु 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 निश्चयेन सुखम् एव आगच्छति। राजेश्वरी भगिनी वदतु शीघ्रम्। आयुष वदतु। राजेश्वरी भगिनी इतः देवालयं गच्छामि। आयुष तिष्ठतु तिष्ठतु। राजेश्वरी भगिनी एकवारं पुनः वदतु। अहम् इतः देवालयं गच्छामि। निश्चयेन मम कृते प्रसादम् आनयतु भगिनी। आयुष वदतु। आयुष वदतु। अहम् इतः पुस्तकालयं गच्छामि। निश्चयेन पठतु पुस्तकानि। राजेश्वरी एक निमिष। विश्वास महोदय नलिनी भगिनी वदतु। अहम् इतः विमानयानं गच्छामि। विमानस्थानकं गच्छामि। विमानस्थानकं गच्छामि। प्रतिमा भगिनी वदतु। गुणशेखर मोहन मोहन महोदय। अहम् इतः केदारं गच्छामि। निश्चयेन गच्छतु। आनंद महोदय वदतु। इतः ग्रन्थालयं गच्छामि। अस्तु समापयामः। ज्ञातवन्तः खलु। इतः मंदिरं गच्छामि। इतः देवालयं गच्छामि। इतः पुस्तकालयं गच्छामि। इतः आपणं गच्छामि। इतः गृहं गच्छामि। इतः रेलयानस्थानकं गच्छामि। इतः वायुयानस्थानकं गच्छामि। इतः
इतः ज्ञातं खलु विजयश्री भगिनी मा लिखतु हे देवी अनन्तरं सर्वं मिलति अग्रे भगिनी माता माता गृहतः मंदिरं गच्छति माता गृहतः मंदिरं गच्छति मंदिरतः माता पुस्तकालयं गच्छति मौनेन भवन्तु कृपया सर्वे अत्र पश्यतु एरो दत्ता अस्ति भगिनी पाठयन्ती अस्ति माता माता कुत्र अस्ति माता गृहे अस्ति माता गृहतः भगिनी माता मंदिरतः पुस्तकालयं गच्छति पुस्तकालयतः माता वित्तकोशं गच्छति पुस्तकालयतः माता वित्तकोशं गच्छति वित्तकोशतः माता कार्यालयं गच्छति माता वित्तकोशतः कार्यालयं गच्छति कार्यालयतः विपणीं गच्छति कार्यालयतः विपणीं गच्छति विपणीतः उद्यानं गच्छति माता विपणीतः उद्यानं गच्छति उद्यानतः वस्त्र आपणं गच्छति उद्यानतः वस्त्र आपणं गच्छति वस्त्र आपणतः पुनः गृहम् आगच्छति इदानीं पुनः ध्यानेन शृण्वन्तु माता गृहतः मंदिरं गच्छति गृहतः मंदिरं गच्छति माता कुतः मंदिरं गच्छति माता गृहतः मंदिरं गच्छति माता मंदिरतः पुस्तकालयं गच्छति माता कुतः पुस्तकालयं गच्छति माता मंदिरतः पुस्तकालयं गच्छति इदानीं विनोद महोदय वदतु माता कुतः वित्तकोशं गच्छति माता पुस्तकालयतः वित्तकोशं गच्छति सम्यक् माता कुतः कार्यालयं गच्छति मुरली महोदय वदतु माता वित्तकोशतः कार्यालयं गच्छति सम्यक् माता कुतः विपणीं गच्छति गायत्री भगिनी वदतु माता कार्यालयतः विपणीं गच्छति माता कुतः उद्यानं गच्छति सुनील कुमार महोदय वदतु माता विपणीतः उद्यानं गच्छति माता कुतः वस्त्र आपणं गच्छति सुशीलेन्द्र महोदय वदतु माता वस्त्र आपणं तः पुनः गृहतम् आगच्छति न माता कुतः वस्त्र आपणं गच्छति माता उद्यानवनतः वस्त्र आपणं गच्छति माता कुतः गृहम् आगच्छति विजयश्री भगिनी वदतु अनम्यूट करोतु भगिनी वस्त्र आपणतः मंदिरं गच्छति गृहम् आगच्छति वस्त्र आपणतः गृहम्
आगच्छति। आम् आम्। हस्तः हस्ततः, लेखनी हस्ततः पतति, लेखनी हस्ततः पतति। मार्गः मार्गतः, मार्गतः अहं मन्दिरं गच्छामि, मार्गतः अहं मन्दिरं गच्छामि। आपणः आपणतः, माता आपणतः गृहम् आगच्छति। चषकः चषकतः, चषकतः जलं पतति। चमसः चमसतः, अनम्यूट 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 कर दो भगिनी, एक बार अनम्यूट करो तो एक बार अनम्यूट। चमसतः रसगोलकं पतति। पेटिका पेटिकातः, बालकः पेटिकातः वस्त्रम् आनयति। उत्पीठिका उत्पीठिकातः, राधा उत्पीठिकातः पुस्तकम् आनयति। पुस्तकं पुस्तकतः, पुस्तकतः ज्ञानम् आगच्छति। भवनं भवनतः, रामः भवनतः उद्यानं गच्छति। वनं वनतः, वनतः नगरं दूरे अस्ति। नगरं नगरतः, नगरतः कार्यालयं निकटे अस्ति। गृहं गृहतः, गृहतः महिला मन्दिरं गच्छति। मन्दिरं मन्दिरतः, मन्दिरतः महिला गृहम् आगच्छति। वाहनं वाहनतः, वाहनतः यात्रिकः पतति। इदानीं वाक्य प्रयोगः अस्माभिः करणीयः। हस्तः, भगिनी एक बार स्लाइड बही करो, स्लाइड बही करो। हस्तः अस्ति, अंकनी अस्ति, अंकनी अस्ति, अंकनी अंकनी अस्ति, हस्त अस्ति। अंकनी कुतः पतति? हस्ततः पतति। हस्ततः पतति। हस्तः अस्ति, हस्तः अस्ति, करवस्त्रम् अस्ति। करवस्त्रं कुतः पतति? करवस्त्रं हस्ततः पतति। उपनेत्रं मुखं, मुखं उपनेत्रं मुखतः पतति। मुखतः उपनेत्रं बहिः करोमि। उपनेत्रं मुखतः बहिः करोमि। हस्तः अस्ति, माला अस्ति, हस्ततः माला निष्कासयामि। हस्तः अस्ति, माला अस्ति, हस्तः अस्ति, माला अस्ति, हस्ततः माला निष्कासयामि। अवगतम्? वाक्यं स्पष्टं? वृक्षः अस्ति, फलम् अस्ति, फलं वृक्षतः पतति। एक बार तिष्ठन्तु, म्यूट् भवन्तु, म्यूट् भवन्तु। वृक्षः भवति, फलम् आगच्छति,
फलम् आगच्छति वृक्ष फलं कुतः पतति फलं वृक्षतः अवगतम् दूरे भवति हस्तः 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 हस्ततः दूरे गच्छति हस्तः हस्ततः दूरे गच्छति अवगतम् एकम् वाक्यं वक्तव्यं यः वाक्यम् इच्छति वक्तुम् इच्छति कृपया स्वस्य नाम चैट बॉक्स मध्ये स्थापयन्तु तस्मै अवसरः दीयते आयुष प्रथम एव नाम भवता अस्ति अनन्तरं मञ्च भगिनी आयुष वदतु अहं निद्रे शय्यातः पतामि न अहम् अहम् अहं पर्यङ्कतः अधः पतामि इति वदतु भवान् बाल एव अस्ति इदानीं लघु एव वदतु वदतु वाक्यं शुद्धं करोतु अहम् अहम् आयुष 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 आगच्छतु वाक्यं शुद्धं करोतु वृक्षतः पतन्ति अहं पर्यङ्कतः पतामि अन्म्यूट् करोतु एकवारम् अनन्तरं वदतु वदतु वाक्यम् अन्म्यूट् करोतु अन्म्यूट् करोतु अहं पर्यङ्कतः पतामि पर्यङ्क यत्र भवान् शयनं करोति पर्यङ्क पर्यङ्क भवति खलु 4/6 इति पर्यङ्क भवति भवान् तत्र शयनं करोतु स्वप्नं पश्यति विमानयानं चालयति भवान् स्वप्नलोके तदा एव भवान् पतति सम्यक् दत्ताराम महोदय वदतु एकं वाक्यम् अहं दासबोध पुस्तकं पठामि न तत्तु सम्यक् एव अहं दासबोध पुस्तकात् ज्ञानं स्वीकरोमि पुस्तकात् ज्ञानं स्वीकरोमि वा मराठी भाषा पठति वा हिंदी भाषा पठति संस्कृत भाषां जानामि किञ्चित् दासबोधं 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 कन्नड भाषा तथा तेलुगु भाषां पठामि अस्तु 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 मानसी भगिनी वदतु मनीषा भगिनी वदतु दूरवाणी हस्ततः पतति सम्यक् एव परन्तु रक्षां करोतु कारणं दूरवाण्या इदानीं जीवनं तत्रैव अस्ति चैतन्य महोदय वदतु रसगोलकः चमचतः पतति चमच नहीं चमसतः चमसतः रसगोलकं पतति वदतु वाक्यं शुद्धं करोतु चमसतः रसगोलकं पतति न तिष्ठतु चमसतः वदतु चमसतः रसगोलकं पतति किमर्थम् एतावत् खादति भवान् पतति तावत् किमर्थं खादति राधिका भगिनी वदतु अस्ति दूरवाणीतः आगच्छति एक निमिष अन्य ध्वनि अपि आगच्छति एकवारं भवती अन्म्यूट् कृत्वा वदतु कृपया अन्म्यूट् कृत्वा वदतु राधिका भगिनी दूरवाणीतः ध्वनि आगच्छति दूरवाणीतः ध्वनि आगच्छति सम्यक् चलति अग्रे इतोपि सुशीलेन्द्र महोदय वदतु वृष्टिः आकाशतः पतति वृष्टिः मेघतः मेघतः वृष्टिः पतति ऐश्वर्या भगिनी वदतु चषकतः जलं पतति श्रीधर महोदय वदतु श्रीधर भट्ट महोदय विजयश्री भगिनी वदतु लेखनी हस्ततः पतति उत्तमम् उत्तमम् मानस पाण्डेयः महोदय वदतु विद्यालयतः बालकाः आगच्छन्ति एकवारं पुनः वदतु विद्यालयतः बालकाः आगच्छन्ति एक्सीलेंट गायत्री भगिनी वदतु पुस्तकतः शब्दानि पठामि वाक्यानि पठामि शब्द तो अयमपि शब्द एव अस्ति शब्दः अस्ति वाक्यं वाक्यानि पठामि इदानीं पश्यतु वाक्यानां रचना तथा तिष्ठन्तु व्यावहारिक वाक्यानां पदानां भवन्तः प्रयोगं कुर्वन्तु उदाहरणार्थं
उदाहरणार्थ अहम गृहतः मंदिरं गच्छामि एकं वाक्यम् अहम कार्यालयतः अहम कार्यालयतः आपणं गच्छामि माता प्रकोष्ठतः पाकशालां गच्छति अहम पाकशालातः भोजनं स्वीकरोमि अहम पाकशालातः चायं पानयामि अहम आपणतः शर्करां क्रीणोमि शर्करा जानन्ति खलु शर्करा अहम आपणतः रसगोलकं क्रीणोमि अहम आपणतः किं लावणिकं क्रीणोमि चैतन्य महोदय न लिखतु जीवने लेखनेन किमपि लाभः न भविष्यति चैतन्य ज्ञातवन्तः खलु न लेखनीयं न भो चैतन्य महोदय न लिखतु वाक्यं वदतु यः वाक्यं वक्तुम् इच्छति कृपया चाट् बाक्स् मध्ये नामानि स्थापयन्तु सर्वे न वदन्तु सर्वे यदि वदिष्यन्ति चेत् पुनः समस्या भविष्यन्ति चाट् बाक्स् मध्ये नामानि स्थापयतु विनोद महोदय वदतु ज्योत्स्ना भगिनी भवती वाक्यम् उक्तवती अनन्तरम् अहं गृहतः कार्यालयं गच्छामि कार्यालयम् अनिता भगिनी वदतु अहं गृहतः कार्यालयं गच्छामि मनीष महोदय वदतु अहं कर्णतः शृणुयामि किञ्चित् उच्चैः वदतु अहं कर्णतः शृणुयामि कर्णतः शृणोमि भवान् महापुरुष एव अस्ति भवतः एकवारं चित्रं दर्शयतु भवतः दर्शनं भवतु एकवारं कुत्र अस्ति भवान् किं नाम मनीष महोदय कुत्र अस्ति भवान् अहमेव न द्रष्टुं शक्नोमि अन्य मनीष जी जय जिनेन्द्र जय लावणिकम् इत्युक्ते भर्जनं कुर्मः सेव पृथकं भवति तस्य उपरि स्थापयति लावणिकं चूडा मिक्सचर इदानीम् आगच्छति अन्य मिक्सचर्स् भवन्ति लवणयुक्तं लावणिकं चिल्का भगिनी वदतु एकं वाक्यम् अद्य गुरुजी अहं वदामि भारती भगिनी एकवारम् अनन्तरं भारती भगिनी एकवारं चिल्का भगिनी अनन्तरं भवति प्रकोष्ठतः नगरत गुरुजी अहं वदामि भारती भगिनी तिष्ठतु एकवारं चिल्का भगिनी अस्ति खलु वदतु पुष्पं फ्लावर वास किंचित उच्चै what do we tell flower vase in Sanskrit? पुष्पाधानी okay पुष्पं पुष्पादानी न भवत्याः ध्वनि किञ्चित् न्यूना अस्ति भगिनी किञ्चित् उच्चै वदतु पुष्पं पुष्पदानी भवति पुष्पं पुष्पधानीतः पुष्पति वाक्यं शुद्धं वदतु एकवारं पुष्पधानी तः हेलो इदानीं वदतु पुष्पदानीं तः पुष्पं भवति पतति पुष्पाधानीतः वदतु एकमेव पदमस्ति पुष्पाधानीतः भिन्नं नास्ति पुष्पाधानीतः पुष्पं पतति वदतु भारती भगिनी वदतु वाक्यं वदतु भारती द्विवेदी भगिनी वदतु हे देवी नगरतः कोरोना महामारी अस्ति अतः अहं गृहात् कार्यालयं न गच्छामि सिद्धम् उत्तमम् नगरे कोरोना महामारी अस्ति अतः अहं गृहतः कार्यालयं न गच्छामि उत्तमम् इदानीं अग्रे अरुण भगिनी अनन्तरं नवीना अनन्तरं अहं कपाटिकातः वस्त्रम् आनयामि
सम्यक् भगिनी। डॉक्टर रंगराजन महोदय। प्रकोष्ठतः हरि ओम महोदय, अहं वदामि। एकनिमिषं तिष्ठतु। हाँ, रंगराजन महोदय किञ्चित् उच्चैः वदतु। अहं वैज्ञानं तग पठामि। अहं वैज्ञानं तग पठामि। हाँ, अस्तु, अग्रे चलामः। हरि ओम महोदय, अहं वदामि। बिन्दु भगिनी, सर्वाणि भगिनी, भवत्या तिस्रा एकत्र एव सन्ति। वदतु का वक्तुम् इच्छति? नाम वदतु आदौ। सर्वाणि अहं वदितुम् इच्छामि। वदतु। आकाशतः नक्षत्रं पतति। ओहो, तदा भवती किमपि इच्छति वा तस्मात् नक्षत्रात्? आं महोदय। दुःखम् इच्छामि। सम्यक्, उत्तमम् उत्तमम्। अस्तु, अग्रे अग्रे। हरि ओम्। इदानीम् एकवारं पश्यन्तु सर्वे, वदन्तु हस्ततः। वदन्तु सर्वे। हस्ततः मार्गः मार्गतः आपणतः चमसतः। इदानीं पश्यतु, एतावत्पर्यन्तं तु अकारान्त पुल्लिङ्ग शब्दः आसन्। इदानीं पेटिका, मापिका, स्त्रीलिङ्ग शब्दाः। पेटिका, पेटिकातः भगिनी, पेटिकातः वस्त्रं ददाति। माता साटिका। पैर धो कराओ आंगन में। हरि ओम्। हरि ओम्। किमर्थं सम्भाषणं कुर्वन्ति भवन्तः? यदि मध्ये एव सम्भाषणं कुर्वन्ति चेत् कथं भविष्यति? स्वस्य म्यूट् स्थापयन्तु यदा किमपि अन्यत्र भाषणीयमस्ति चेत्। अत्र किञ्चित् व्यवधानम् आगच्छति। अस्तु, पेटिका, माता पेटिकातः वस्त्राणि ददाति। मापिका, मापिकातः इति एकं पदमस्ति। उत्पीठिका, उत्पीठिकातः। उत्पीठिकातः दूरवाणीम् आनयामि। पुस्तकं, पुस्तकतः नपुंसकलिङ्ग शब्दमस्ति। पुस्तकं, भवनं, वनं, नगरं, गृहं, मन्दिरं, सुखम्। एकवारं भगिनी पुनः स्लैड् बहिः करोतु। इत्युक्ते केवल अकारान्त भवतु, पुल्लिङ्ग भवतु, स्त्रीलिङ्ग भवतु, यत्किमपि भवतु, तः इति योजयति चेत् ततः दूरे भवति, तः गच्छति। इदानीम् अहं प्रमोदः इन्दोरतः, अहम् इन्दोरतः देहलीं गच्छामि। न चिल्का भगिनी न लिखतु, भवती लेखने कोऽपि लाभः न भविष्यति। अहम् इन्दोरतः देहलीं गच्छामि। अहं देहलीतः हरिद्वारं गच्छामि। अहं हरिद्वारतः केदारनाथं गच्छामि। अहं केदारनाथतः लक्ष्मणपुरं गच्छामि। लक्ष्मणपुरं गच्छामि। अहं लक्ष्मणपुरतः कोलकाता नगरं गच्छामि। कोलकाता नगरतः अहं भुवनेश्वर नगरं गच्छामि अथवा भुवनेश्वरं गच्छामि। अहं भुवनेश्वरतः रामेश्वरं गच्छामि। अहं रामेश्वरतः मल्लिकार्जुनं श्रीशैलं गच्छामि। अहं श्रीशैलतः गुरुवायूरं गच्छामि। अहं गुरुवायूरतः त्रिशूरं गच्छामि। अहं त्रिशूरतः बेंगलुरु नगरम् आगच्छामि। अहं बेंगलुरु नगरतः मुंबई नगरम् आगच्छामि। अहं मुंबई नगरतः पुण्यपत्तनं प्राप्नोमि। पुण्यपत्तनं पुणे। अहं पुण्यपत्तनं प्राप्नोमि। अहं पुण्यपत्तनतः पुनः उज्जयिनीम् आगच्छामि। अहम् उज्जयिनीतः इन्दोरम् आगच्छामि। ज्ञातं?
भवन्तः कुत्र कुत्र प्रवासं कृतवन्तः गतवर्षे एके यः वक्तुम् इच्छति तेन चैट बॉक्स मध्ये स्वस्य नाम स्थापनीयम् भवन्तः गतवन्तः तस्य चैट बॉक्स मध्ये यः प्रथम क्रमाङ्के नाम स्थापयति महोदय प्रयोगं करणीयमस्ति महोदय एकवारं शृणोतु कृपया शृणोतु अहं पाकशालातः भोजनं खादामि पाकशालातः भोजनं स्वीकरोमि भोजनं खादामि न शक्यते महोदय अहं तिष्ठतु देवी तिष्ठतु कः अस्ति गुणशेखरन् वदतु भो गुणशेखरन् एतावत् समय न स्वीक्रियते ऐष्णा भगिनी वदतु अहं पन्तनगरतः लक्ष्मणपुरम् आगच्छामि इतोपि मनीषा भगिनी वदतु अहं मुम्बईतः पुणे नगरं गच्छामि अहमस्मि चेत् गच्छामि राइट जया भगिनी वदतु जया भगिनी तिष्ठतु अहं पुण्यपत्तः मुम्बै गच्छामि एकवारं शुद्धं वाक्यं वदतु भगिनी अहं पुण्यपत्तनतः पुण्यपत्तनतः मुम्बै गच्छामि मुम्बईं गच्छामि अथवा मुम्बै नगरं गच्छामि रत्ना भगिनी वदतु रत्ना भगिनी तुलसीराम महोदय वदतु अहं सज्जनगढ़तः गोंदावली नगरं गच्छामि जय जय रघुवीर समर्थ मधु अहं बेंगलुरु नगरतः पुणेपट्टनं गच्छामि पुण्यपट्टनं गच्छामि अहं बेंगलुरुतः अथवा बेंगलुरु नगरतः पुण्यपत्तनं गच्छामि अथवा पुण्यपत्तन नगरं गच्छामि अहं बेंगलुरु नगरतः पुण्यपट्टनं गच्छामि सम्यक् रोहन महोदय रोहन दीक्षित आं महोदय युगे युगे श्री भगवान वैकुंठतः मृत्युलोकम् अवतरति आद्य भवता दर्शनमपि तदेव मृत्युलोक एव भवान् आगतवान् अस्ति वा वा रोहन जी दीक्षित भवान् तु सर्वशिक्षित अस्ति राजेश्वरी भगिनी वदतु एकं पदम् राजेश्वरी भगिनी अहं बेंगलुरु नगरतः हैदराबाद गच्छामि भाग्यनगरम् अस्ति तस्य नाम भाग्यनगरम् अहं बेंगलुरु नगरतः भाग्यनगरं हे लक्ष्म्याः देव्याः स्थानमस्ति खलु भाग्यनगरं भाग्यलक्ष्मी Can't we say Hyderabad? Can't we say Hyderabad? अस्तु राजरन्दन् किमस्ति RAJRNDRAN राजेन्द्रन् वदतु भो राजेन्द्रन् अहं कोयम्बत्तूर् नगरतः पलनीं गच्छामि कोयम्बत्तूर् नगरतः पालक्काड नगरं गच्छामि अहं कोयम्बत्तूर् नगरतः एर्नाकुलं गच्छामि अहं कोयम्बत्तूर् नगरतः अलवाई गच्छामि एवं सम्यक् उत्तमं पूर्वनाम कोणियम्मन् पुत्तूर् अस्ति महोदय अहं वदामि वर्षे भाग्यनगरं तः भाग्यनगरतः
काशीनगरे गच्छामि। काशीनगरं गच्छामि। काशीनगरं गच्छामि। हा, काशीनगरतः कुत्र गच्छति भवती? विश्वनाथदर्शनं गच्छामि। काशी विश्वनाथदर्शनं तः गच्छामि। न न न, अहम् नगरतः काशीं गच्छामि अथवा काशीनगरं गच्छामि। काशीनगरतः कुत्र गच्छति? मन्दिरं गच्छति। अरे काशीं गतवती चेत् नम्म मन्दिर दर्शनं करिष्यति, गंगा स्नानं करिष्यति, कालभैरव दर्शनं करिष्यति, दुर्गा दर्शनं करिष्यति, अन्यत् किम्? अनन्तरं किं करिष्यति? तत्रैव तिष्ठति वा? साध्वी देवी माता भविष्यति वा? जपं करिष्यति वा? किं करिष्यति? अग्रे अग्रे सर्वं जातं भवति। 8 दिनानि स्थितवती, अनन्तरं कुत्र गमिष्यति? पुनः भाग्यनगरम् आगच्छति। अनन्तरं ट्रेन् वा भाग्यनगरम् आगच्छति। काशीतः भाग्यनगरम् आगच्छामि। न वाक्यं वदतु, सिद्धं करोतु, वाक्यं सिद्धं वदतु। ओके, अनन्तरं काशीतः भाग्यनगरम् आगच्छामि। सम्यक्। इदानीं पश्यतु, इदानीं तु आगच्छामि। एकवारं प्रधानमन्त्री महोदयः भारतदेशतः अमेरिकां गच्छति। प्रधानमन्त्री महोदयः अमेरिकातः ऑस्ट्रेलिया देशं गच्छति। प्रधानमंत्री महोदयः ऑस्ट्रेलिया देशतः इस्राएल देशं गच्छति। प्रधानमंत्री महोदय इस्राएल देशतः श्रीलंका देशं गच्छति। प्रधानमंत्री महोदय श्रीलंका देशतः नेपाल देशं गच्छति। प्रधानमंत्री महोदय नेपाल देशतः भारतम् आगच्छति। माता गृहतः प्रातः काले उद्यानं गच्छति। उद्यानतः गृहम् आगच्छति। गृहतः मन्दिरं गच्छति। मन्दिरतः गृहम् आगच्छति। गृहतः कार्यालयं गच्छति। कार्यालयतः आपणं गच्छति। आपणतः गृहम् आगच्छति। स्पष्टम्? इदानीं के महापुरुषाः सन्ति भवत्सु, के संस्कृत पंडिताः सन्ति? विनोद कुमार जी, अद्य भवान् केवल मौनेन एवमेव स्थितवान् अस्ति, एकमपि वाक्यं न उक्तवान्। भवतः उपरि क्रोधं कुर्वन् अस्मि अहं, युद्धं भविष्यति इदानीम् आवयोः मध्ये। वाक्यानि वदतु, एकं वाक्यं वदतु भवान्। अहं बंगलौर नगरतः देहलीं गच्छामि। न वाक्यं सिद्धं करोतु, वाक्यं सिद्धं। बेंगलुरु नगरतः देहलीं गच्छामि। हाँ, केवल देहली में गच्छतु, तत्र देहल्यां मध्ये सर्वे नेतारः एव सन्ति। अस्तु, देहलीतः अयोध्या नगरं गच्छामि। जय श्रीराम। जय श्रीराम। अग्रे, अस्तु, अग्रे चलतु। प्रतिमा भगिनी का अस्ति, वदतु। जी वदतु वाक्यम्। अस्तु, एकः नूतन नाम अस्ति, अतुल महोदय वदतु। अतुल महोदय, प्रतिमा भगिनी तिष्ठतु भवती। अतुल महोदय, अनन्तरम् अनिमेष, द्वौ नूतनौ। आग्रा नगरतः छत्रपति शिवाजी महाराजः महाराष्ट्रम् आगच्छति। आगच्छति, सम्यक् चलति, उत्तमं, बहु उत्तमं, सम्यक्। अनिमेष। अहं मुम्बै नगरे तः उज्जैन अहं मुम्बै नगरतः उज्जैने गच्छति। उज्जैनीं गच्छामि। अहं मुम्बै नगरतः उज्जैनी। सुजाता भगिनी न लिखतु। अस्तु, अहं मुम्बै नगरतः उज्जैनी
गच्छामि। वाक्यं शुद्धं करोतु अनिमेष जी। अहं मुम्बै नगरतः उज्जैन नगरतः अहं मुम्बै नगरतः उज्जैनीं गच्छामि। गच्छामि। एक्सीलेंट। थैंक यू। विवेक कुडे। गुरुजी अहं वदतु। अहं नान्देडतः मुम्बै नगरं गच्छामि। सम्यक्। नान्देडतः संभाजीनगरं गच्छतु, समीपे अस्ति। संभाजीनगरं गच्छामि। तत्र देवगिरि अस्ति। देवगिरि तत्र गच्छतु। नान्देडतः संस्कृतनगरी अस्ति, प्रथमविद्यापीठ अस्ति नान्देड नगर। एलोरा गच्छन्तु, वेरूळ गच्छन्तु, लेणीं पश्यतु। प्राची भगिनी वदतु। प्राची भगिनी वदतु। अहं विद्यालयतः गृहम् आगच्छामि। राजीव तुपास्की अन्तिमम् अस्ति। अहं भाग्यनगरतः बद्रीनाथ गच्छामि। अस्तु, जयतु, जय बद्रीनाथ। अग्रे भगिनी प्रवेश जी। प्रवेश जी, प्रवेश जी, प्रवेश जी श्रूयते न? अग्रे चलामः। आम्। फलं वृक्षः पतति। फलं वृक्षतः पतति। पुस्तकं स्यूततः पतति। मेघः जलं मेघतः पतति। मुखं दन्तः मुखतः पतति। वाहनं यात्रिकः वाहनतः पतति। सोपानं कलशः सोपानतः पतति। पेटिका वस्त्रं पेटिकातः आनयति। वाटिका पुष्पं वाटिकातः आनयति। शाला पुस्तकं शालातः आनयति। वस्तु विपणीतः आनयति। प्रसादः काशीतः आनयति। जलं नदीतः आनयति। अग्रे गच्छामः महोदय। इदानीं प्रश्नः अस्ति। कथं हिमालयः हिमालयः कथम् अस्ति? हिमालयः सम्यक् अस्ति। पुष्पं पुष्पं कथम् अस्ति? पुष्पं सम्यक् अस्ति। बालिका बालिका कथं हसति? बालिका सम्यक् हसति। विराटः कथं क्रीडति? विराटः सम्यक् क्रीडति। अमिताभः कथं नटति? अमिताभः सम्यक्
नटति। मधुरं कथम् अस्ति? मधुरं सम्यक् अस्ति। आम् महोदय। कथं सम्यक्। इदानीं सचिन् महोदय वदतु एकं वाक्यं। नमस्कार। वाक्यं त्वं कथम् अस्ति? अहं सम्यक् अस्ति। न त्वं नास्ति, भवान् कथम् अस्ति? सम्यक् अस्ति। भवान् कथम् अस्ति? सम्यक् अस्ति। अहं सम्यक् अस्मि, उत्तरमेव भवति। अहं सम्यक् अस्मि। धन्यवादः। सन्दीप महोदय। सन्दीप महोदय। आम्, संजय महोदय। संजय महोदय। आयुष महोदय। आम् महोदय। वदतु एकं वाक्यं। बद्रीनाथः कथम् अस्ति? बद्रीनाथः सम्यक् अस्ति। अत्र एव तथा यथा बालकः कथं, बालिका कथं हसति? बालिका सम्यक् हसति। आम् महोदय। अग्रे गौरव महोदय वदतु। अहं कथं पठामि? अहं सम्यक् पठामि। सम्यक्। अहं कथं पठामि? अहं सम्यक् पठामि। समीचीनम्। आम्, सुनील महोदय वदतु। अमिताभः कथं नटति? अमिताभः सम्यक् नटति। भगिनी वदतु। संस्कृतवर्गः कथम् अस्ति? संस्कृतवर्गः सम्यक् अस्ति। सम्यक्। संस्कृतवर्गः कथम् अस्ति? संस्कृतवर्गः सम्यक् अस्ति। श्रीधर महोदय। श्रीधर महोदय। श्रीधर महोदय। नेहा भगिनी वदतु। नेहा भगिनी। रोहन महोदय। रोहन महोदय। विनीता भगिनी। विनीता भगिनी। वरुण महोदय। विद्यालयं कथम् अस्ति? विद्यालयं सम्यक् अस्ति। मोहन महोदय। मम आरोग्यं सम्यक् अस्ति। दिनेश महोदय। दिनेश महोदय। दिनेश महोदय। गणेश महोदय वदतु। अहं वदामि वा जि? गणेश महोदय। गणेश महोदय। रवि महोदय। रवि महोदय वदतु। पद्मनाभमन्दिरं कथम् अस्ति? पद्मनाभमन्दिरं सम्यक् अस्ति। सम्यक्। प्रतिमा भगिनी। रसगोलकं कथम् अस्ति? रसगोलकं मधुरं सम्यक् मधुरम् अस्ति। मधुरम् अस्ति, सम्यक् अस्ति। आम्, अस्तु भगिनी अग्रे चलतु। शीघ्रं मन्दं। शशकः शीघ्रं धावति। शशकः शीघ्रं धावति। कच्छपः
मन्दं गच्छति कच्छपः मन्दं गच्छति अश्वः अश्वः शीघ्रं धावति अश्वः शीघ्रं धावति गजः मन्दं चलति गजः मन्दं चलति बसयानं बसयानं शीघ्रं चलति बसयानं शीघ्रं चलति वृषभशकटं मन्दं चलति शुनकः शुनकः शीघ्रं धावति शुनकः शीघ्रं धावति अजा मन्दं चलति अजा मन्दं चलति सम्यक् शीघ्रं मन्दम् अत्र गतिसम्बन्धः भवति यथा रेलयानं रेलयानं भवति रेलयानं कथं गच्छति रेलयानं शीघ्रं गच्छति रेलयानं कथं गच्छति रेलयानं शीघ्रं गच्छति लोकयानं बसयानं मन्दं गच्छति शीघ्रं मन्दम् युवकः शीघ्रं धावति युवकः शीघ्रं धावति वृद्धः मन्दं धावति वृद्धः मन्दं धावति शीघ्रं मन्दं स्पष्टमस्ति आम् हरि महोदय वदतु एकं वाक्यं शान्तिभाई महोदय हरि महोदय नास्ति चेत् शान्तिभाई महोदय शीघ्रं शीघ्रं वदन्तु महोदय Hello, I have a question. अहं वदामि हरि भाई Mayuri Mahoday mentioned अहं वदामि Shigram Dhavati. So I was wondering what is the difference between Dhavati and then you mentioned Vruddham Mandam Dhavati and you said Balakah Shigram Dhavati. Shigram is for fast and Mandam is for slow. I hope that is clear. Dhavati means running and running. Runs fast and walks slowly. The stress is on Shigram and Mandam. Shigram is fast, Mandam is going slow. Okay, thank you. Right. Thank you, ma'am. कार्यानं शीघ्रं धावति अहं वदामि अध्यापकः विवेक महोदय महोदय वदामि वा आम् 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 वृषभशकटं शीघ्रं न चलति मन्दं मन्दं गच्छति मन्दं मन्दं चलति गच्छति शीघ्रं शीघ्रं अहं वदति अध्यापकः कथं वदति अध्यापकः संस्कृतं शीघ्रं वदति छात्रः कथं वदति छात्रः संस्कृतं मन्दं वदति सम्यक् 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 पवित्र भगिनी अहं वदामि पवित्र भगिनी निसर्ग महोदय अहं वदामि भाषिका शीघ्रं वार्ता करोमि बिंदु भगिनी धीमं मध्य मन्दं मनीष जैन महोदय कार्यानं शीघ्रं चलति एकं वाक्यं न वाक्यद्वयं वदतु कार्यानं शीघ्रं गच्छति
द्विचक्रिका मन्दं गच्छति। केवलम् एकमेव न, रेलयानं शीघ्रं गच्छति, लोकयानं मन्दं गच्छति। युवकः शीघ्रं धावति, वृद्धः मन्दं धावति। कच्छपः शीघ्रं गच्छति, शुनकः शीघ्रं धावति। पीटी उषा शीघ्रं धावति, अहं मन्दं धावनं करोमि। अहं मन्दं चलामि, पीटी उषा शीघ्रं धावति। रत्ना भगिनी वदतु। रत्ना भगिनी कृष्णा वदतु। कृष्णा महोदय वदतु। अश्वः शीघ्रं धावति, गजः मन्दं गच्छति। पठनं शीघ्रं भवति, लेखनं मन्दं भवति। वाक्यानि वदन्तु। शंकर महोदय वदतु। शंकर। संस्कृतं पठते समये समयं शीघ्रं चलति, अन्यत्र मन्दं चलति। घटी शीघ्रं चलति। आयुष वदतु शीघ्रं। व्याघ्रः शीघ्रं धावति, गर्दभः मन्दं चलति। मातृभाषा शीघ्रं वदति, संस्कृतं मन्दं वदति। गायत्री भगिनी वदतु। अहं संस्कृतं शीघ्रं पठामि, तेलुगु भाषां मन्दं पठामि। मा उहलु मा उच्छ्वासालु जयमगुमाता भारतमाता। किमर्थं तेलुगु अपि सम्यक् एव भाषा अस्ति, वक्तव्यं सम्यक्। इतोपि अग्रे ये न उक्तवन्तः नवीना बी वदतु। एकमपि पदं न वदति भवान्। बस्यानं शीघ्रं चलति, वृषभषटकः मन्दं चलति। पश्यतु चैतन्यजी एवं कुर्वन्नस्ति। किमर्थं निद्रा न आगच्छति वा? निद्रा आगच्छति वा? ऐश्वर्या भगिनी अनन्तरं वदतु। भवती बहु वाक्यानि उक्तवती। कुमार महोदय। कुमार महोदय शीघ्रं चलति। न अन्य न वदतु। कुमार महोदय ज्येष्ठ अस्ति। श्रीकृष्ण भिडे महोदय वदतु। एकं वाक्यम् अनम्यूट करोतु, अनन्तरं वदतु। तिष्ठतु। अनम्यूट करोतु, वदतु। अनम्यूट कृत्वा वदतु। श्रीकृष्ण भिडे महोदय। अद्य पुण्यनगरे मेघं मन्दं वर्षति। मेघः मन्दं वर्षति। अग्रे दुर्गा पाठक भगिनी का अस्ति वदतु। एकमपि पदं न उक्तवती इदानीं पर्यन्तम्। अश्वः शीघ्रं धावति, गजः मन्दं चलति। सम्यक्। भानुमति भगिनी वदतु। YS गुप्ता महोदय। 815612500937 कस्य अस्ति क्रमाङ्कः वदतु शीघ्रम्। 815612500937। गौरव त्रिवेदी महोदय वदतु। एकं पदं वदतु। अनम्यूट करोतु शीघ्रम्। बालकः विद्यालयतः गृहपर्यन्तं शीघ्रं धावति। वाह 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 वाह। अहं कार्यालयं मन्दं मन्दं गच्छामि, तदपि वदतु। वेङ्कट महोदय वदतु। वितास्ति कुत्र अस्ति भवती? अन्म्यूट् कृत्वा वदतु एकं पदं। कुत्र भवती शुनकं भ्रामयन् कुर्वन्? भवत्या तद् अन्तर्जाल समस्या। अन्वेष। अहं शीघ्रं जामि। शीघ्रं किम् उक्तवती भगिनी? अहं शीघ्रं चलामि। शीघ्रं चलामि।
अहं वदामि अस्तु अस्तु तिष्ठतु महोदय, कृपया तिष्ठन्तु। नूपुर अहं नामानि एतदर्थं स्वीकुर्वन् अस्मि, केचन केवल अत्र आगत्य अन्म्यूट् कृत्वा वीडियो आफ कृत्वा तिष्ठन्ति, तावदेव वक्तव्यं खलु। नूपुर भगिनी, नूपुर सुन्दर कः अस्ति वदतु। अहं शीघ्रं चलामि, मम माता मन्दं चलति। सन्न्यस्वरा राव का अस्ति वदतु। सन्न्यस्वरा राव। फोरेस्ट अरुण रितेश। वाह वाह वाह, सर्वे महापुरुषाः सन्ति। अहं शीघ्रं चलामि, मम माता मन्दं चलति। विमानं शीघ्रं चलति, महानौका मन्दं चलति, हरिणः शीघ्रं धावति, गजः मन्दं चलति। अक्षदा कुलकर्णी वदतु, एकमपि पदं न उक्तवती अद्य भवती। शशकः शीघ्रं धावति, कूर्मः मन्दं चलति। राजीव जीएम। मानस के.आर. पांडे, मानस कुमार पांडे। एकता, हाँ वदतु महोदय श्रीमन्। अहं मन्दं वदामि, भवान् शीघ्रं वदतु। भवान् नूतनं पाठस्य आरम्भं कृतवान्। अहम् उच्चैः वदामि, भवान् निश्चयैः वदति। निश्चय इत्युक्ते मन्दस्वरेण वदति। नूतनं पाठं स्वीकुर्मः। उच्चैः नीचैः। इदानीं कृपया स्लाइड चेंज करोतु भगिनी, कृपया स्लाइड परिवर्तनं। ओ सिंहः उच्चैः गर्जति। किं करोति? बिडालः, बिडालः मन्दं गर्जति, मन्दं ध्वनिं करोति। सिंहः उच्चैः गर्जति। राजू तुपासक्री वदतु, एकं पदं वदतु। मन्दं उच्चैः निश्चैः वदतु। निश्चय अथवा शनैः। नेहा आर। संजीवनी। वाह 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 वाह। किमर्थं सन्ति भवन्तः अत्र? कैलास सेल्वी, रोहित बागोरा। सिंहः उच्चैः गर्जति। महोदय बिल्ली को क्या बोलते हैं? बिडालः, बिडालः, बिडालः बिडालः पुल्लिंगे भवति, बिडाला अथवा बिडाली स्त्रीलिंगे भवति। ओके। बिडालः निश्चय वदति वदति। चिन्ता नास्ति। देवांग मंकड़ महोदय। हरि ओम, हरि ओम। भगिनी स्लाइड बहिः करोतु किञ्चित्। मूर्ति महोदय, मूर्ति महोदय। महोदय। पुत्र्याः नाम किम्? पुत्र्याः नाम वेदज्ञा। वेदज्ञा भगिनी कुत्र अस्ति? आगच्छतु कृपया। अत्र नास्ति अद्य। पदं वदतु। अत्र नास्ति महोदय। अच्छा अस्तु, भवानेव वदतु। वाक्यत्रयं वदतु, वाक्यत्रयम्। एकमेव। अहं अहम् उच्चैः वदामि, कक्षायां छात्राः नीचैः वदन्तु। पीता, पीता। सुजाता भगिनी भवती लेखन कार्यं कुर्वन्नस्ति। मां कोप
लोकं करिष्यामि भवत्याः उपरि न लिखतु युद्धं करिष्यामि भवत्याः सह लेखनं मास्तु लेखनं मा करोतु पिता कथं वदति पिता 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 उच्चैः वदति माता माता निश्चयैः वदति माता लालयति खलु माता मन्दं वदति शनैः वदति पिता पिता उच्चैः वदति करोतु माता कथं वदति करोतु बेटा करोतु वाक्यानि वदन्तु चैट बॉक्स मध्ये नाम स्थापयन्तु हा गायत्री भगिनी वदतु एकं वाक्यं हा अनन्तरं शंकर महोदय पिता माता उच्चैः वदति किम् ध्वनिक्षेपम् उच्चैः वदति उच्चैः वदति पिता माता न माता पश्यतु माता यावत् कुपिता भवतु तथापि तस्याः ध्वनिः तथा स्वरः तु अधः एव भवति परन्तु पिता सामान्य भाषणे अपि सः तु तथैव गर्जयति एव सः सिंहः एव भवति खलु गृहे पिता गृहे सिंहः एव तावदेव दुर्गा तस्य उपरि उपविशति तदा एव तो शान्तः भवति वीणा महोदय वदतु वीणा महोदय ध्वनिवर्धक उच्च वदतु उच्चैः वदति उच्चैः ध्वनिं करोति ध्वनिवर्धक उच्चैः ध्वनिं करोति सम्यक् गर्जति गर्जति सम्यक् चैतन्यः भवान् उत्तमं लिखति रोहन महोदय वदतु एकं वाक्यं प्रमोदय महोदय उज्जै गच्छति एवं वा प्रमोदय महोदय उज्जै खादति उच्चै खादति उज्जै वदति पदति उज्जै पदति अहं वदामि का भगिनी अस्ति अहं वदामि वदतु भारती भगिनी वदतु अहं श्रीरामस्य कथाम् उच्चैः पठामि बालकः मन्दं रामं नामं जपति बालकः राम नाम मन्दं जपति मन्दं वदति सम्यक् इतोपि प्रवेश महोदय प्रवेश जी अस्ति वा आम् स्क्रीन शेयर करोमि वा महोदय आम् अग्रे करोतु आम् अत्र उच्चैः शनैः तत्र ध्वनिसम्बन्धः भवति तत्र गतिसम्बन्धः आसीत् गजः उच्चैः गर्जति अजा शनैः गर्जति अग्रे चलामः इदानीं प्रश्नः किमर्थं स्थालिका स्थालिका किमर्थं स्थालिका किमर्थं स्थालिका भोजनार्थं स्थालिका भोजनार्थं योगासनं योगासनं किमर्थं योगासनं किमर्थं स्वास्थ्यवर्धनार्थं ग्रन्थालयः ग्रन्थालयः किमर्थं ग्रन्थालयः पठनार्थं ग्रन्थालयः पठनार्थं
लेखनी लेखनी किमर्थं लेखनी लेखनार्थं लेखनी लेखनार्थं आम् भगिनी स्थालिका किमर्थं स्थालिका भोजनार्थं योगासनं किमर्थं योगासनं स्वास्थ्यरक्षणार्थं ग्रन्थालयः किमर्थं ग्रन्थालयः पठनार्थं लेखनी किमर्थं लेखनी लेखनार्थं तथैव बालकः मन्दिरं गच्छति बालकः मन्दिरं गच्छति बालकः किमर्थं मन्दिरं गच्छति बालकः दर्शनार्थं मन्दिरं गच्छति किमर्थं दर्शनार्थं छात्रः छात्रः विद्यालयं गच्छति छात्रः किमर्थं विद्यालयं गच्छति छात्रः पठनार्थं किमर्थं पठनार्थं पठति एकवारं शृण्वन्तु पठति पठनार्थं पठति पठनार्थं लेखनं लेखनार्थं भोजनं भोजनार्थं चिन्तनं चिन्तनार्थं स्नानं स्नानार्थं आनन्दः आनन्दार्थम् आम् इदानीम् एकमेकं वाक्यं वदन्ति आम् मुरलीकृष्ण महोदय वदतु हरि ओम् मुरलीकृष्ण महोदय ग्रन्थालयः किमर्थं ग्रन्थालयः पठनार्थं ग्रन्थालयः किमर्थं ग्रन्थालयः पठनार्थं पठनार्थं महेश महोदय वदतु शंकर महोदय वदतु भाषा किमर्थं भाषा अभिव्यक्तार्थं भाषणार्थं भाषा किमर्थं भाषा भाषणार्थं अहं वदतु कृष्ण वदतु आम् शान्तिभाई महोदय वदतु अनन्तरं हरिकृष्ण महोदय औषधालयं किमर्थं सम्यक् कारणम् औषधालयम् अस्ति औषधि किमर्थम् औषधि स्वास्थ्यवर्धनार्थम् आम् महोदय वदतु हरि महोदय कृष्ण वदतु अहं वदामि गायत्री भगिनी वदतु जीवनं किमर्थं जीवनं सर्वेभ्यः सेवनार्थं सर्वेषां कृते सेवनार्थम् आम् गायत्री भगिनी अनन्तरम् आयुष महोदय जलं किमर्थं जलं पिबर्थं पानार्थं पानार्थं सुनील महोदय वदतु तालिका किमर्थं तालिका भोजनार्थं तालिका भोजनार्थं रंगराजन महोदय देवालयं किमर्थं देवालयं पूजा देवालयः किमर्थं देवालयः पूजनार्थं दर्शनार्थं वदतु देवालयं किमर्थं देवालयः किमर्थं देवालयः किमर्थं देवालयः पूजनार्थं पूजनार्थं सम्यक् श्रीधर महोदय सुजित महोदय जलं किमर्थं जलं प्रक्षालनार्थं प्रक्षालनार्थं पानार्थं सम्यक् एव
प्रयाग महोदय वदतु। रुचा भगिनी मुखवेष्टनं किमर्थं? मुखवेष्टनं स्वास्थ्यरक्षणार्थं। मुख आवरणं किमर्थं? मुख आवरणं स्वास्थ्यरक्षणार्थं। स्वास्थ्यरक्षणार्थम्। उमा भगिनी वदतु। पृथकं किमर्थं? पृथकं शयनार्थं। पृथकं किमर्थं? पर्यङ्कः किमर्थं? शयनार्थं। पर्यङ्कः किमर्थं? तत्र यदा प्रश्नः भवति चेत् तस्य उपरि किञ्चित् अधिकं बलं भवेत्। यथा प्रश्नः वयं पृच्छामः तथैव तादृशं भावः आगच्छेत्। पर्यङ्कः किमर्थं? पर्यङ्कः किमर्थं? पर्यङ्कः शयनार्थं। तथा यथा स्थालिका भवति, स्थालिका किमर्थं? स्थालिका भोजनार्थं। किमर्थं? आम्, तत्र तादृशं किञ्चित् भावः आगच्छेत्, तेन एव ज्ञानं भवति प्रश्नः अस्ति या उत्तरमस्ति। अग्रे महोदय वदतु भगिनी। आम्, शस्त्र किमर्थं? शस्त्रः युद्धार्थं। शस्त्र युद्धार्थं। शस्त्रं किमर्थं? तत्र प्रश्नं तथैव भवतु, शस्त्रं किमर्थं? शस्त्रः युद्धार्थं। शस्त्रम् अस्ति, तत्र नपुंसकलिङ्गे अस्ति। शस्त्रं युद्धार्थं। शस्त्रं किमर्थं? शस्त्रं किमर्थं? शस्त्रं युद्धार्थं। युद्धार्थं न युद्धार्थं समस्तपदमस्ति। युद्धार्थं। दूरवाणी किमर्थं? किमर्थं? संभाषणार्थं। दूरवाणी किमर्थं? दूरवाणी संभाषणार्थं। घटिका किमर्थं? अहं संस्कृतं ज्ञानार्थम् आनन्दार्थं पठामि। पुनः वदतु एकवारम्। अहं संस्कृतं ज्ञानार्थम् आनन्दार्थं पठामि। सम्यक्। पूर्वं प्रश्नमपि, इदानीं प्रश्नः अपि करोतु। संस्कृतं किमर्थं पठामि? संस्कृतं ज्ञानार्थं पठामि। अहं संस्कृतं किमर्थं पठामः? अहं ज्ञानार्थम् आनन्दार्थं पठामि। घटिका किमर्थं? घटिका समयार्थं। समय दर्शनार्थं। सम्यक्। प्रस्तुतम् समयार्थमपि चलति। प्रस्तुतः अन्तर्जालं संस्कृत संभाषणार्थम्। अन्तर्जालं किमर्थं? अन्तर्जालं संस्कृत संभाषणार्थम्। आम् महोदय। उपनेत्रं किमर्थं? उपनेत्रं नेत्रार्थं। दर्शनार्थं। कूपी किमर्थं? कूपी जलनार्थं। वित्तकोश किमर्थं? वित्तकोश धन स्थापितार्थम्। Is it correct? धन स्थापनार्थं। वित्तकोशः किमर्थं? वित्तकोशः धन स्थापनार्थं। वित्तकोश धन स्थापनार्थं। संगणकं किमर्थं? संगणक ज्ञान वर्धनात्मक। नहीं तो मैं बात करना बंद कर दूंगी। केवल स्लाइड चले दू। योगा स्थालिका किमर्थम? योगासनम किमर्थम? पठनम किमर्थम? लेखनम किमर्थम? भोजनम किमर्थम? चिंतनम किमर्थम? तादृशानि एतादृशानि पदानि स्वीकुर्वन्तु। आसन्दः किमर्थम?
आसन्दः उपवेशनार्थम् उत्साह किमर्थम् उत्साह जीवनार्थं क्रीडा किमर्थं क्रीडा स्वास्थ्य वर्धनार्थं क्रीडा स्वास्थ्य किमर्थम् इदानीं मम प्रश्नः अस्ति उत्तराणि ददतु भवान् चारुशीला भगिनी भवत्याः कृते प्रश्नः अस्ति भवती किमर्थं नाटकं पश्यति अहम् आनन्दार्थं नाटकं पश्यामि चिल्का भगिनी भवती किमर्थं पुस्तकं पठति भवती ज्ञान अर्थे अहम् ज्ञानार्थं पुस्तकं पठति राधा किमर्थं ध्यानं करोति गायत्री भगिनी उत्तरं ददातु राधा किमर्थं ध्यानं करोति राधा मनःशान्ति प्राप्त्यर्थं ध्यानं करोति आत्मविकासार्थं राधा आत्मविकासार्थं ध्यानं करोति नवीन नवीन किमर्थं भोजनं करोति नवीनः what do we call for चिल्का भगिनी वदतु उत्तरं चिल्का भगिनी बहु कालात् यत्नं कुर्वन्ति अस्ति वदतु उत्तरं वदतु अहम् आरोग्यार्थं भोजनं करोमि शंकर महोदय संस्कृतं किमर्थं पठति अहं संस्कृतं ज्ञानार्थं पठामि विनोद महोदय भवान् किमर्थं पुत्रं तर्जयति तर्जयति तर्जनं किं करोति अध्ययनं न करोति तर्जनं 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 भवान् किमर्थं पुत्रं तर्जयति रे भो वदतु ज्ञानार्थं तर्जति किमर्थं ज्ञानार्थं ज्ञानार्थम् अस्तु सुजाता भगिनी भवती किमर्थं शयनं करोति एतावती चिन्तां भवती करोति चेत् अद्य आरभ्य शयनं मा करोतु आजीवनं पठतु समापयतु अग्रे शिवशंकर काला महोदय भवता कृते प्रश्नः अस्ति भवान् शिवशंकर महोदय रोदनं करोति किमर्थं रोदनं करोति अहं विश्रामवास्ते शयनं करोमि माताजी गता भवता समय गतः एकवारं यानं रेल यानं यदि स्थानं त्यजति चेत् पुनः नागच्छति भवती एतावत् कालं चिन्तयन्ति अहं मन्दं वदतु मन्दं चिन्तयतु न प्रत्युत्पन्नमतिः आवश्यकी चिन्तयतु मन्दं वदतु न मन्दं वदतु चिन्ता नास्ति तदेव सम्यक् मत्सदृश राक्षस ध्वनिमान् निष्कासयतु भवती उत्तमां ध्वनिमेव निष्कासयतु मम ध्वनि तो राक्षसा ध्वनि तथा दुर्गा भगिनी भवती किमर्थं रोदति रोदिति किमर्थं अहं न रोदति अहं न रोदामि रोदिमि वा रोदामि अहं न रोदामि किमर्थं न रोदति भवती माता न तर्जयति तत् ताडयति पति ताडयति भवत्या सम्पूर्ण विश्वे भवती वदन्ती अस्ति पति ताडयति इति तस्य उपरि केस् भविष्यति मा वदतु अत्र मा वदतु भारती भगिनी राममयी माता जी गुरुजी
हाँ जी गुरुजी ना जी भ्राता वदतु। जी भ्राता। अस्मि भवत्या। भवती अयोध्यां किमर्थं गच्छति? अहं दर्शनम दर्शनार्थम् अयोध्या गच्छामि। ये सप्तदिनानि जातानि इदानीमपि तीता अन्तिममध्ये गडबड कुर्वन्तः सन्ति अहं अहं दर्शनामि अयोध्या गच्छामि। अहं दर्शनार्थम् अयोध्यां गच्छामि। गच्छामि। हाँ दुर्गा भगिनी भवती इस्रायेल् मध्ये अस्ति खलु? आं महोदय। भवती किमर्थम् इस्रायेल् देशं गतवती? शिक्षणार्थम्। उत्तरं पूर्णं वाक्यं पूर्णं वदतु। अहं शिक्षणार्थम् इस्रायेल् देशं आगतवती। नागराज रंग महोदय, भवान किमर्थं चलचित्र पिधानं स्थापयति? भवान नमस्कारः। एकवारं वदतु। भवान किमर्थं चलचित्रं पिधानं कृतवान् अस्ति इति मम प्रश्नः आसीत्। उत्तरं ददातु। कुत्र? अत्र भवता वीडियो पिधानम् आसीत् खलु? भवता वीडियो आफ् कृतवान् आसीत् भवान्। किमर्थं? किञ्चिदर्थं तत्र अंतर्जाल समस्या। इदानीं पश्यतु, उत्तरं भिन्नम् आगच्छन् अस्ति। पश्यतु, अवधानं कुर्वन्तु। तदर्थमेव अयं प्रश्नः आसीत्। भवान् किमर्थं, बालकः किमर्थं रोदति? बालकः किमर्थं रोदति? केवल अर्थम् इति एव न वक्तव्यम्। इदानीं नूतनपदानां तत्र संयोगः करणीयः। बालकः किमर्थं रोदिति? पिता ताडयति, तदर्थं सः रोदति। इतोपि अग्रे पदानि मिलिष्यन्ति। सुनील कुमार महोदय, भवान् किमर्थं स्नानं करोति भो? अहम् आरोग्यार्थं स्नानं करोमि। डॉक्टर विवेक कुडे महोदय, भवान् किमर्थम् आसन्दे उपविशति भो? अहम् आरामार्थ आसनं आराम अहं न वदामि इति कश्चन ज्येष्ठ उक्तवान् आसीत्। अहं सौख्यार्थं, सौख्यं, भवान् सुखस्य अनुभवं करोति खलु तत्र उपविश्य? सौख्यार्थं, परन्तु अधिकं सौख्यं मा प्राप्नोतु, नो चेत् स्थूलः भविष्यति। कृश भवितव्यम्। अस्माकं पश्यतु, नवीनः कृश अस्ति, प्रवेश महोदय कृश अस्ति, अस्माकं सुखस्य अनुभूति। अहमपि स्थूलः अस्मि। पश्यतु, स्थूल न भवितव्यं, कृश भवितव्यं। अहं स्थूलं। स्थूल। मधु भगिनी, भवती किमर्थं हसति? स्वास्थ्यार्थम् हसति। अहं हसामि। विश्वास नवरे महोदय अद्य एकमपि वाक्यं किमर्थं न उक्तवान्? मन्त्रं किमर्थं? मम प्रश्नः अस्ति, अद्य भवान् किमर्थं वाक्यं न उक्तवान्? Sorry, I can't answer this. Why? भवान् किमर्थं वाक्यं न उक्तवान्? Uttavan, I did not understand Uttavan. अहम् आङ्ग्लभाषायां मौनव्रतम् अतः वाक्यं न उक्तवान्। उत्तरं सुशीलेन्द्र उत्तरं ददातु। सी मुरली महोदय उत्तरं ददातु। सी मुरली महोदय किम् उत्तरमस्ति? अन्म्यूट् करोतु। क्वेश्चन प्लीज। भवान्
किमर्थं वाक्यं न उक्तवान्? अहं वाक्यं can't understand. भवान् न पृच्छतु। चिन्तनं नास्ति, चिन्तनं। अहं वदतु महोदय। न पठति। कौशिकी भगिनी उत्तरं ददातु। अहं वाक्यं न तिष्ठतु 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 न न न न न इदानीं भवतां परीक्षा एव अस्ति। अद्यैव सर्टिफिकेट् दास्यामि महोदय। अद्य अहं वदतु। कौशिकी भगिनी तिष्ठन्तु तिष्ठन्तु तिष्ठन्तु। माताजी तिष्ठतु, देवी तिष्ठतु तिष्ठतु तिष्ठतु। अनम्यूट करोतु, अनम्यूट करोतु, अनम्यूट करोतु। कौशिकी भगिनी भवती किमर्थं वाक्यं न उक्तवती? अत्यन्तं सरलमस्ति उत्तरं यार। पठन्ति। का वदति? सुनीता भगिनी, सुनीता श्रीराम साने साने न जानामि। भवान् न पृच्छतु अपि। भवान् प्रश्नं न कृतवान्, एतदर्थम् अहं वाक्यं न उक्तवान्। पश्यतु, मन्दं मन्दम् अस्माकं चिन्तनं स्वप्नमपि संस्कृतेन भवेत्। स्वप्नं यदि आगच्छति रात्रौ कोऽपि पृच्छति, आङ्ग्लभाषया भवतु वा मातृभाषया भवतु, स्वप्नमपि संस्कृतेन आगच्छेत्। अहं गच्छामि, अहम् आगच्छामि, अहं खादामि, अहं पिबामि, चषकम् आनयतु, जलम् आनयतु, दुग्धं पिबतु, माता आगच्छतु, माता ताडयतु, माता तर्जयतु। स्वप्नमपि संस्कृतेन भवेत्, स्वप्नमपि। इदानीं तु केवल प्रवेशद्वारमेव अस्ति। लीलावती ग्रन्थः पठनीयः अस्ति खलु? लीलावती ग्रंथ तो एतस्मात् बहु अधिक अग्रे अस्ति। भारतीय ज्ञानस्य भण्डार एव संस्कृतमस्ति। वयं स्वस्य जीवनं संपूर्ण नाशितवन्तः, संस्कृतं न पठितवन्तः। वयं यत् पठनीयम् आसीत् तद् न पठितवन्तः। वास्तविकं जीवनं किमस्ति? ज्ञानभण्डारः कुत्र अस्ति? संस्कृतम् अस्ति, संस्कृते अस्ति। एकं शास्त्रं यदि भवन्तः पठन्ति चेत् अथाह सागर अस्ति, अथाह सागर। भवान् सागरे यावत् निमज्जः भवति, यावत् गच्छति तावत् भवती रत्नानि प्राप्तुं शक्नोति। तदा भवान् तत्र गच्छतु, तावदेव, तत्रैव भवतु। जीवने अन्यत् किमपि नास्ति। यदा भवान् तत्र भवति चेत् भवान् सर्वं प्राप्तुं शक्नोति। किं न मिलति सागरे, किं न मिलति? समुद्र मथन समय विषमपि आगच्छति, रत्नानि अपि आगच्छन्ति, अमृतमपि आगच्छति। भवान् भवति यद् इच्छति तत् सर्वं तत्र प्राप्तुं शक्नोति। परन्तु तथा भवतः मनसि तथा भवेत्। स्वप्नमपि संस्कृतं भवेत्, स्वप्नमपि। सङ्कल्पः आवश्यकं। जीवनं यावत् अस्मि तावत् संस्कृतं पठिष्यामि, यावत् अस्ति। एतत् सर्टिफिकेट् कोर्स् अस्ति, त्यजतु। प्रमाणपत्र स्वीकृत्य भवती कुत्रापि भ्रमति, भवान् कुत्रापि भ्रमति चेत् तत्र लाभाय नास्ति। जीवनं संस्कृतं भवेत्। यत् किमपि अस्ति, भवान् भवती पठतु, आङ्ग्लं पठतु, वैदेशिकं यदस्ति तत् सर्वं पठतु, नास्ति तत्र संशयः। यत् अस्ति तत् पठन्तु। परन्तु मम जीवनम्, अहं भारतीयः अस्मि, अहं भारतीयः अस्मि। पश्यतु, एकं पदस्य उच्चारणं, पदं, शब्दः कथम् आगच्छति, वर्णः कथम् आगच्छति। भवता उदरे या उष्मा अस्ति, भवता नाभि प्रदेशे उदरे या उष्मा अस्ति, यदा सा बहिः गच्छति, वायु गमन समये यत्र वायोः स्पर्शः भवति ततः एव वर्णः आगच्छन्ति। यदि कंठे स्पर्श भवति चेत् का खा गा घा खा ग, यदि जिह्वा भवति चेत् छ छ ज झ छ ट ठ ड ड ढ न प फ फ भ म, यत्र यत्र सा उष्मा, सा वायु गमन समय यत्र स्पर्शं करोति ततः ध्वनि आगच्छति, ततः शब्दः आगच्छति। एतावत् अत्यन्तं श्रेष्ठा भाषा, अत्यन्ता श्रेष्ठा भाषा। एकं पदमपि किमर्थमस्ति तस्य उत्तरमस्ति, संस्कृते अस्ति। तदर्थं संस्कृतं पठनीयं। संस्कृताय जीवनं, तदर्थं संकल्पः आवश्यकं। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा।
मया सदैव संस्कृतेन गौरवं भवतु। संस्कृतं पठनेन गौरवं भवतु। गौरवमयी भाषा अस्ति। अर्वाचीनापि अस्ति, पुरातनी अपि अस्ति, अर्वाचीनापि अस्ति। सर्वेषां भारतीयानां, केवल भारतीयानां न एव सम्पूर्ण विश्वस्य माता संस्कृतमेव अस्ति। यत् किमपि पदं भवन्तः वदतु, फादर कुतः आगतः, पित्र, स्टार, तारा, तारा शब्दतः स्टार आगतः, यत् किमपि अस्ति, बहु किमपि अस्ति, भाषणार्थं समयः नास्ति। परन्तु संस्कृतं यदि लोके न भविष्यति चेत् लोक शून्यमस्ति, प्रपंच शून्यमस्ति। प्रपंचे यत्किमपि अस्ति, लोके यत्किमपि अस्ति, संपूर्ण संस्कृतमेव अस्ति। किं नास्ति संस्कृते? तदर्थं सर्वे अपि संकल्पं स्वीकुर्वन्तु। संस्कृतम् अत्र किमस्ति? किमस्ति? कपालमस्ति। कपालमस्ति। ज्ञान भंडारम। हाँ, अत्र यद् गच्छति जन्मनिमित्तं न भवति, जन्म जन्मान्तरं भवति। अस्माकम् आत्मना सह तदेव गच्छति। पश्यतु, लघु आसीत् आद्य शङ्कराचार्यः, लघु 8-9 वर्षीय बालः 80 वर्षीय मण्डलमिश्रेण सह सम्भाषणं कृतवान्। कीदृशी तस्य एतत् सर्वं कुतः आगच्छति? ज्ञान गतजन्मना यत् सञ्चितं ज्ञानमस्ति तत् सर्वम् अग्रिमजन्मनि अपि गच्छति। ज्ञानमेव आवश्यकं जीवने। धनं तु आगच्छति। भगवान् अस्मान् अत्र जन्म दत्तवान् अस्ति। रोटिका तत्तु सर्वे खादन्ति एव, सर्वे कुर्वन्ति। पशवः कुर्वन्ति, वयं मानवः तदेव कुर्मः वा? किमर्थम्? अस्माकम् ईश्वरेण अस्माकं कृते एका बुद्धिः दत्ता अस्ति। बुद्धिः, तां बुद्धिं वयम् अधिकं वर्धयामः। ज्ञानं, ज्ञान विद्या प्राप्ति। विद्या इत्युक्ते तत् सर्टिफिकेट् न। विद्या अलौकिक, अलौकिक विद्या। किम् अस्ति संसारः? हू आई एम, अहं कः अस्मि, एषा सृष्टि का अस्ति, एतत् अवयोः कः सम्बन्धः, मया कुत्र गन्तव्यं, ज्ञानं मिलति। अयमेव विज्ञानमपि तथैव चिन्तयति, विज्ञानमपि तथैव चिन्तयति। पूर्णात् पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। विज्ञानमपि वदति इन्फिनिटी माइनस इन्फिनिटी इज इक्वल टू इन्फिनिटी, इन्फिनिटी डिवाइडेड इन्फिनिटी इज इक्वल टू इन्फिनिटी, इन्फिनिटी मल्टीप्लाई इन्फिनिटी इज इक्वल टू इन्फिनिटी, इन्फिनिटी इन्फिनिटी इन्फिनिटी। एतत् सर्वं ज्ञानम् अस्माकं समीपे अस्ति। वयं पूर्णात् पूर्णमिदं न पठितवन्तः, वयं इन्फिनिटी पठितवन्तः। अस्माभिः पूर्णात् पूर्णमिदं पठनीयं। समापयामः कक्षा। महोदय सचिन अम्बे महोदय स्वीकरोतु। अद्य सचिन अम्बे महोदय अनम्यूट करोतु। सर्वे सुखिनः सर्वे सन्तु निरामयाः। स्वीकरोतु। भवन्तु सुखिनः सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, सर्वे मा कदामः। ओम शांति हरि ओम। राम राम सर्वेभ्यः। जयतु संस्कृतम, जयतु भारतम। आचार्य जी, प्रमोद पंडित जी नमो नमः जी। कल वो जो कक्षा हुई थी, कल जो कक्षा हुई थी उसमें उन्होंने बताया था काफी कुछ। उसमें हमें आगे करना हो तो क्या तरीका है उसका करने का आगे? क्योंकि एआई और उसके एकवारं पञ्चदिनाङ्कानन्तरम् अस्माकम् एतत् सम्पूर्णं समाप्तो भविष्यति। पञ्चमदिनाङ्क मूर्ति महोदय, महोदय पञ्चदिनाङ्कं यावत् एषा कक्षा अस्ति खलु? पञ्चदिनाङ्कमेव। नूतनम् अनिमेजी नूतना सूचना दद्मः, चिन्ता नास्ति। धन्यवाद। सर्वेभ्यः वदन्नस्मि, सर्वेभ्यः भवन्तः यावत् इच्छन्ति तावत् वयं संस्कृतं पाठितुं शक्नुमः। भवताम् इच्छा निश्चयेन धन्यवादः महोदय। नमस्ते सर्वेभ्यः। नमस्ते। धन्यवादः महोदय।